अथासि सदाशिवध्यानम्। ॐ डिं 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 कदडिम्बडिम्बडमरूपाणौ सदाय शवये पुं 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 कदसर्पजालहृदयं गङ्गं च घण्टारवम् वं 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 कदवं वहनं कारुण्यपुण्यपरम् भं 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 कदभं नयनं ध्यायेत् शिवं शङ्करम् यावत् तोयधराधराधर धराधाराधरा भूधरा यावत् चारु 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 चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यशः। यस्याग्रे द्राटि द्राटि टुटु टुटु ममलं टन्ट टन् टन्ट टन्टम् तैलं तैलं तु तैलं कुकु कुकु कुकुं सङ्घङ्क खङ्क सङ्घङ्कम् डंसं डंसं डुडंसं डुहि डुहि चकितं भूपकं भूयनालम् ध्यायस्ते विप्रगाहे सवलति समसवसः पातु वः चन्द्रचूड गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितम् खट्वाङ्ग च सितं सितः च वृषभः कर्णे सिते कुण्डले गङ्गाफने सिता जटा पशुपते चन्द्रराशितो मूर्धनि सोमं सर्वसितो ददातु विभवं पापक्षयं सर्वदा।